पुण्डरीकाक्ष नमस्ते पुरुषोत्तम नमस्ते सर्वलोकात्मन् नमस्ते दिग्मचक्रिणे नमो ब्रह्मण्यदेवाय गोब्राह्मणहिताय च जगद्धिताय कृष्णाय गोविन्दाय नमो नमः ब्रह्मत्वे सृजते विश्वम् स्थितौ पालयते नमः रुद्ररूपाय कल्पान्ते नमस्तुभ्यम् त्रिमूर्तये देवायक्षासुरा सिद्धा नागा गन्धर्व किन्नरा पिशाचा राक्षसाश्चैव मनुष्या पशवश्च ये पक्षिणस्थावराश्चैव पिपीलिकसरीसृपा भूम्यापोऽग्निर्नभो वायु शब्दस्पर्शस्तकारसः रूपम् गन्धो मनो बुद्धिः आत्मा कालस्तथा गुणा एतेषाम् परमार्थश्च सर्वमेतत्त्वमच्युत विद्या विद्ये भवान् सत्यम् असत्यम् च विशामृत प्रवृत्तम् च निवृत्तम् च कर्म वेदोदितम् भवान् समस्त कर्म भोक्ता च कर्मोपकरणानि च त्वमेव विष्णो सर्वाणि सर्वकर्मफलम् च यत् मय्यन्यत्र तथा शेष भूतेषु भुवनेषु च तवैव व्याप्तिरैश्वर्य गुणसंसूचिका प्रभो त्वां योगिनश्चिन्तयन्ति त्वां यजन्ते च यज्विना हव्यकम्